ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम। आया आहि सुषोमाहिता इन्द्रा सोमं पिबा इमं येदं बर्हिः सदो मम आत्वा आब्रह्मा युजाहरे वहतामिन्द्रकेशिना उपाब्रह्माणि न शृणु ब्रह्माणस्त्वा वयं युजासो ओमपामिन्द्रसोमिनाः सुतावन्तो हवामहे इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणाः इन्द्रं वाणीरनुषत इन्द्र इद्धर्योः स च सम्मिश्ला आवचो युजा इन्द्रो वज्रेहिरण्ययाः इन्द्रो दीर्घाय चक्षसा सूर्यं रोहयद्दिवे विगोभिरद्रेमैरयत इन्द्रं वो विश्वतस्परे हवामहे जनेभ्यः अस्माकमस्तोके बालः व्या आन्तरिक्षमतिरन्मदे सोमस्य रोचना इन्द्रो यदभिनद्बलम् उद्गा आजदङ्गेरोभ्य आविष्कृण्वन् गुहा आसतेः अर्वाञ्चन्नुनुदे बलम् इन्द्रेण रोचना दिवो दृढानि द्रुम्हितानि च स्थिराणि न पराणुदे अपामोर्मिर्मदन्निवास्तोमा इन्द्राजिरायते विते मदा अराजिषुः इन्द्रेण संहिदृक्षसे सञ्जग्मानो अबिभ्युषा मन्दोसमानवर्चसा अनवद्यैरभिद्योभिर्मखः सहस्वदर्च्यते गणैरिन्द्रस्याकाम्यैः आदः स्वधामनो पुनर्गर्भत्वमेरेरे दधा नाम यज्ञियम् इन्द्रो दधेचो अस्तभिर्वृत्राण्यप्रतिष्कुतः जघाननवतेर्नवा इच्छन्नश्वस्य यच्छिरः पर्वतेष्वपश्रितं तद्वेदच्छर्यणावते अत्राह घोरामन्वतानामात्वष्टोरपेच्यम् इत्था चन्द्रमासो गृहे वाचमष्टापदीमहं नवस्रक्तिमृतस्पृशम् इन्द्रात्परे तन्वं ममे अनुत्पारोदसे उभे क्रक्षामाणमकृपेताम् इन्द्र यद्दस्युहा भावः उत्तिष्ठन्नोजसा सह पीत्वेषि प्रे अवेपयः सोममिन्द्रचमूसुतम् भिन्धि विश्वा अपद्विषः परे बाधो जहि मृधाः वसोस्पार्हं तदा भरा यद्वीडाविन्द्रा यत्स्थिरे यत्पर्शाने परा आभृतं वसोस्पार्हं तदा भरा यस्य ते विश्वमानुषो भूरेर्दत्तस्य वेदते वसोस्पार्हं तदा भरा प्रसम्राजं चर्षणेनामिन्द्रं स्तोतनव्यङ्गैर्भिः नरं नृषाहं मंहिष्ठं यस्मिन्नुक्थानिरण्यन्ते विश्वानि च श्रवस्या अपामवो न समुद्रे तं सुष्टुत्याविवासे ज्येष्ठराजम्भरे कृत्स्नं महोवाजिनं सनिभ्याः अयमुते समातसि कपोता इव गर्भधिं वचस्तच्चिन्न ओहसे स्तोत्रं राधानां पते गिर्वा आहो वीरायस्य ते विभूतिरस्तु सुनृता ऊर्ध्वस्तिष्ठान ऊतयेऽस्मिन् वाजे एष तक्रतो समन्येषु ब्रवावहै
प्रणेतारं वस्यो अच्छाकर्ता आरञ्ज्योतिः समत्सु सासह्वांसं युधामित्रा आन स नः पप्रिः पारयाति स्वस्ति नावा पूरुहूतः इन्द्रो विश्वा अतिद्विषाः सत्पन्ना इन्द्रावाजेभिर्दशस्या च गातु या च अच्छा आचनः सुम्नन्ने एषे तमिन्द्रं वाजयामसि महे वृत्राय हन्तावे सवृषा आवृषभो भूवत इन्द्रः सदा मने कृत ओजिष्ठः समदे एहितः द्युम्नि श्लोकी स सौम्यः गिरा वज्रो न सम्भृतः सबलो अनपच्युतः ववक्षरुष्वो अस्तृतः इन्द्रामिद्गाथिनो बृहदिन्द्रामर्केभिरर्किणाः इन्द्रं वाणीरनुषता इन्द्र इद्धर्योः स च सम्मिश्ला आवचो युजा इन्द्रो वज्रे हिरण्ययाः इन्द्रो दीर्घाय चक्षसा आसूर्यं रोहयद्दिवे विगोभिरद्रेमैरयत आया आहि सुषोमाहिता इन्द्रा सोमं पिबा इमम् एदं बर्हिः सदो मम आत्वा ब्रह्मायुजा हरे वहतामिन्द्रकेशिना उपा ब्रह्माणि न शृणु ब्रह्माणस्त्वा वयं युजासो ओमापामिन्द्रसोमिनाः सुतावन्तो हवामहे युञ्जन्ते वृद्ध्नमरोषं चरन्तं परे तस्थुषाः रोचन्ते रोचनादिवे युञ्जन्त्यस्याकाम्या हरे विपक्षसारथे शोणा आधुष्णो ध्रुवाः सा केतुं कृण्वन्ना केतवेपेशो अमर्या अपेशसे समोषद्भिरजायथाः उदोत्यञ्जातवे एदसन्देवं वहन्ति केतवाः दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः सूराय विश्वचक्षसे अदृश्यन्नस्य केतवो विरश्मयो जनान् अनो भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शतो ज्योतिष्कृदसि सूर्या विश्वामाभासि रोचना प्रत्यं देवानां विशः प्रत्यङ्मुदे एषे मानुषेः प्रत्यं विश्वं स्वदृशे एनापावक चक्षसा भुरण्यन्तं जनान् अनो त्वं वरुण पश्यासि विद्या मे एषे रजस्पृत्वहर्मिमानो अक्तुभिः पश्यञ्जन्मानि सूर्या सप्तत्वा आहरितो रथे वहन्ति देवसूर्या शोचिष्के एषं विचक्षणम् अयुक्तसप्तशुञ्जुवः सूरो रतस्य नप्त्याः ताभिर्याते स्वयुक्तिभिः अभित्वा वर्चसा गिरः सिञ्चन्ति राचारण्यवाः अभिवत्सन्नधेनवाः ता अर्षन्ति शुभ्रियः पृञ्चन्तेर्वर्चसा प्रियः जातं जात्रिर्यथा आहृदा वज्रा आपवासाद्यः कीर्तिर्म्रियमाणमावहन्न मह्यमायुर्घृतं पयाः आयङ्गौः पृश्नीरक्रमीदसदन्मातरं पुरः पितरं च प्रयन्स्वाहा अन्तश्च रतिरोचना अस्य प्राणादापानतः व्याख्यन्महेशः स्वाहा त्रिंशद्धामा विराजते वाक्पतङ्गो अशिश्रियत प्रतेवस्तोरहर्युभिः यच्छक्रावाचमारोहन्नन्तरिक्षं शिशासतः सन्देवा अमदन्वृषा
शक्रोवाचमदृष्टा योरोवाचो अदृष्णुहि मम हिष्ठा आमदर्दिवे शक्रोवाचमदृष्णुहि धामा धर्मन्विराजते विमादन् बर्हिरासरन्न तं वो ओदस्ममृतेशहं वसो ओर्मन्दानमन्धसः अभिवत्सन्नस्वसारेषु धेनवा इन्द्रं गेर्भिर्न वामहे द्युक्षं सुदानुं तवेशेभिरावृतं गिरिन्नपूरो भोजसं क्षुमन्तं वाजं शतिनं सहस्रिणं मक्षो गोमन्तमीमहे तत्त्वा आयामि सुवीर्यं तद्ब्रह्मा पूर्वचित्तये येनायतिभ्यो भृगवेधने हिते येन प्रस्कण्वामावेथा येन समुद्रमसृजो महीरपस्तदिन्द्रावृष्णीते शवाः सद्यस्सो अस्य महीमानसन्नशेयं क्षोणीरनुचक्रदे कन्नव्यो अत सेनान्तुरो गृणीतामर्त्याः न हीन्वस्य महीमानमिन्द्रेयं स्वर्गृणन्ता आनाशुः कदोस्तुवन्त ऋतयन्त देवता ऋषिः को विप्रा ओहते कदा हवं मघवन्निन्द्रसुन्वातः कदोस्तुवात आगमः अभिप्रवस्सुराधसामिन्द्रामर्चा यथा आविदे योजरेतृभ्यो मघवा आपुरो वसः सहस्रेणेवा शिक्षते शतानि एके वा प्रजेगाति धृष्णो याहन्ते वृत्राणि दाशुषे गिरेरेवा प्ररसा अस्य पिन्विरे दत्राणि पुरो भोजसः प्रसुश्रुतं सुराधसामर्चा शक्रमभिष्टाये यस्सुन्वतेस्तु वते काम्यं वसो सहस्रेणेवामंहाते शतानि एकाहेतयो अस्य दुष्टरा इन्द्रस्य समिषो महीः गिरिर्न भुज्मा भगवत्सु पिन्वते यदें सुता अमन्दिषुः वयं घत्वा सुतावन्ता आपो न वृत्तबर्हिषः पवित्रस्य प्रस्रवणेषु वृत्रहन्परिस्तोतारा आसते स्वरन्तित्वा सुतेन रोवसो निरेक उक्थिनाः कदा सुतं तृषाण ओका आगमा इन्द्रास्वब्दे वावंसगः कण्वे एभिर्दृष्णावादृशद्वाजं दर्शि सहस्रिणं विषङ्गारूपं मघवन्विचर्षणे मक्षो गोमन्तमीमहे क एं वेद सुते स चापिबन्तं कद्वयो ओदधे अयं यः पुरो विभेनत्योजसा मन्दानः क्षिप्रन्ध्यसः दाना मृगो न वा आरणः पुरुत्राचरथं दधे न किष्ट्वा नियमादा सुते गमो महांश्च रस्योजसा य उग्रः सन्ननिष्टृतस्थिरोरणाय संस्कृतः यदि स्तोतुर्मघवा शृणबद्धवम्नेन्द्रो यो सत्यागमत विश्वाः पृतन अभिभूतारन्नरं सजोस्ततक्षोरिन्द्रं जजनुश्च राजसे कृत्वा वरिष्ठं वरा आमुरे मुतोग्रमोजिष्ठं तवसं तरस्विनं समीं रेभासो अश्वरन्निन्द्रं सोमस्य पीतये स्वर्पतिं यदें मृधे धृतव्रतो ह्योजसा समूतिभिः नेमिन्नमन्ते चक्षसामेषं विप्रा अभीश्वरा सुदेतयो वो अद्रुहोऽपि तरस्विनः समृक्वाभिः तमिन्द्रं जो हवेमि मघवा नमुग्रं सत्रा दधा नाम प्रतिष्कुतं शवांसि
मंहिष्ठो गेर्भिराचा यज्ञियो ववर्तद्रायेनो विश्वा आसुपथा कृणोतु वज्रे या इन्द्राभुजा आभरस्पर्वान् असुरेभ्यः स्तोतारामिन्माघवन्नस्य वर्धया ये च त्वे वृक्तबर्हिषः यमिन्द्रदधीशे त्वमश्वं गां भागमव्यायम् यजमाने सुन्वति दक्षिणावते तस्मिन् तं धेहेमापणौ इन्द्रो मदाय वावृधे शवासे वृत्राः नृभिः तमिन्महत्स्वाजिषूते मर्भे एहवामहे सवाजे एषो प्रणो विशत असेहिवे एरासेन्योऽसि भूरि परा ददिः असेदभ्रस्याचिद्वृधो यजमानाय शिक्षसि सुन्वते भूरि ते वसो यदोदीरत आजयो धृष्णवे एधीयते धना युक्ष्वामदच्युता हरेकं हनः कं वसो दधोऽस्मान् इन्द्रावसो ददः मदे मदेहिनो ददिर्यूथा गवा मृजुक्रतोः सङ्गृभाय पुरुषतो भाया हस्त्यावसो शिशिहिराय आभरा मादयस्व सुते स च शवासे शूराराधासे विद्माहित्वा आपुरो वसुमुपाकामान् ससृज्महेथा नो वेता भावा एते ता इन्द्रजन्तवो विश्वं पुष्यन्ति वार्यम् अन्तर्हिख्यो जनानामर्त्यो वेदो अदा आशुषां तेषान्नो वेद आभरा सुरूपकृत्नमूतये सुदुघामिव गोदुहे जुहुमसिद्यविद्यवे उपानः सपानागाहि सोमस्य सोमपाः पिबा गोदा इद्रेवतो मदाः अथा आते अन्तामानां विद्यामाशुमतेनां मानो अतिख्या आगाहे शुष्मिन्तामन्न ऊतये द्युम्निनं पाहे जागृविम् इन्द्रा सोमं शतक्रतो इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसो इन्द्रातानि ता आवृणे अगन्निन्द्राश्रवो बृहद्युम्नं दधिष्वदुष्टरम् उत्ते शुष्मन्तिरामसे अर्वावतो न आगह्यथो शक्रपरावताः लोको यस्ते अद्रिवा इन्द्रे हतता आगाहे इन्द्रो अङ्गमहद्भयमभीषदपाचुच्यवत स हि स्थिरो विचर्षणिः इन्द्रश्च मृडयाति नो ननः पश्चादघं न शत भद्रं भवाति नः पुरः इन्द्रा आशा आभ्यस्परे सर्वा आभ्यो अभयङ्करत जेता शत्रून् विचर्षणिः क एं वेद सुते स चापिबन्तं कद्वयो दधे अयं यः पुरो विभेनत्योजसा मन्दानः क्षिप्रन्धासः दानामृगो न वा रणः पुरुत्रा च रथं दधे न किष्ट्वा नियमादा सुते गमो महांश्च रस्योजसा य उग्रः सन्ननिष्कृतस्थिरो रणाय संस्कृतः यदे स्तोतुर्मघवा शृणबद्धवन्नेन्द्रो यो शत्यागमत वयं घत्वा सुतावन्ता आपो न वृक्तबर्हिषः पवित्रस्य प्रस्रवणेषु वृत्रहन्परे स्तोतारा आसते स्वरन्ति त्वा सुतेन रोवसो निरेक उक्थिनाः कदा सुतं तृषाण ओका आगमा इन्द्रा स्वब्देवा वंसागः कण्वे एभिर्दृष्णा वा धृषद्वाजं दर्शि सहस्रिणम्
पिशङ्गारूपं मघवन्विचर्षणे मक्षो गोमन्तमीमहे श्रायन्त इवा सूर्यं विश्वेदिन्द्रस्य भक्षता वसु निजाते जनामाना ओजसा प्रतिभागन्नदि एधिमा अनर्षरातिं वसुदामुपस्तु हि भद्रा इन्द्रस्य रातयाः सो अस्या कामं विधातो नरो ओषते मनो ओदानाय चोदयन् वन्माहान् असि सूर्या बडा आदित्यमहान् असि महस्ते एष तो महेमापानस्ततेद्धादे एव महान् असि वत्सु ऊर्याश्रवसा महान् असि सत्रादे एव महान् असि मह्ना देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् उदुत्ये मधुमत्तमागिरास्तोमा आस ईरते सत्राजितो ओधनासा अक्षेतो तयो वाजयन्तो रथा इव कण्वा इव भृगवः सूर्या इव विश्वामिद्धीतमानशुः इन्द्रं स्तोमेभिर्महयन्त आयवः प्रियमेधासो अस्वरन् उदिन्वस्य रिच्यतें शोधनं न जिज्ञुषाः य इन्द्रो हरेवान्नदभन्त्येतं रिपो दक्षं दधाति सोमिने मन्त्रमखर्वं सुधेतं सुपेश सन्दधात यज्ञियेष्वा पूर्वेश्च न प्रसेतयस्तरन्ते तञ्ज इन्द्रे कर्मणा भुवत एवाह्यसि वीरायुरेवाशूरा उत स्थिरः एवा ते राध्यं मनः एवा रातिस्तु वे मघा विश्वे एभिर्धायि धातृभिः अधा आतिदिन्द्रमे स च मोषु ब्रह्मेवा तन्द्रायुर्भुवो वाजानां पते मत्स्वा आसुतस्य गोमातः एवाह्यस्य सूनृता आविरप्सि गोमते महे पक्वा शाखा न दाशुषे एवाहिते विभूतय ऊतया इन्द्रामावते सद्यश्चित्सन्ते दाशुषे एवाह्यस्या काम्यास्तोमा उक्थं चाशंस्या इन्द्राय सोमापीतये तन्ते मदं गृणीमसे वृषणं पृत्सु सा आसहिम् उलोककृत्नमद्रिवो हरिश्रियं येनाद्योते एंष्याय वे मनवे च विवेदेथा मन्दानो अस्य बर्हिषो विराजसे तदद्याचित्त उक्षिनो नुष्टुवन्ति पूर्वथा वृषापत्नीरपूजया दिवे देवे तं वाभिप्रगायत पुरुहूतं पुरुष्टोतम् इन्द्रं गेर्भिस्तवेशमा वेवासता यस्याद्विबर्हासो बृहत्सहो दाधारारोदसे गिरेन्द्रज्रान् अपस्वरवृषत्वाना सराजसि पुरुष्टुतन् एको वृत्राणि जिघ्नसे इन्द्राजैत्रा आश्रवस्या आचायन्तवे वयमुद्वामा पूर्व्यस्थूरन्न कच्चिद्भरन्तो वस्यवाः वाजे चित्रं हवामहे उपत्वा कर्मन्नूतये स नो युवोग्रश्चक्रामायो धृषत त्वामिध्यवेतारं ववृमहे सखाय इन्द्रसानसिं यो न इदमिदं पुरा प्रवस्या आनेनायातमो वस्तुषे सखाय इन्द्रामूतये हर्यश्वं सत्पतिञ्चर्षणे स हंसहिष्मायो अमन्दता आतु नः सवायते गव्यामश्व्यं स्तोतृभ्यो मघवा आशतम्
इन्द्राय सामगायत विप्राय बृहते बृहत धर्मकृते विपश्चिते पनस्य वे त्वमिन्द्राभिभूरसि त्वं सूर्यमरोचयः विश्वकर्म विश्वदेवो महान् असि विभ्राजन् ज्योतिषा स्वा आरगच्छो रोचनं दिवः देवास्ता इन्द्रसख्याय एमिरे तं वभिप्रगायत पुरुहूतं पुरुष्टोतम् इन्द्रङ्गेभिस्तवेषमावेवासता यस्य द्विबर्हसो बृहत्सहो दाधारा रोदसे गिरेन्रज्रान् अपस्वर्वृषत्वाना सराजसि पुरुष्टुतन् एको वृत्राणि जिघ्नसे इन्द्रा चैत्रा आशवस्य आचायन्त वे इमानुकम्भुवनाशेषधामेन्द्रश्च विश्वे च देवाः यज्ञं च नस्तन्वं च प्रजां च आदित्यैरिन्द्रः सह चेकृपाते आदित्यैरिन्द्रः सगणो मरुद्भिरस्माकं भूत्ववेता तनूनाम् हत्वा य देवा असुरान्यदायन् देवादेवत्वमभिरक्षमाणाः प्रत्यञ्चमर्गमनयञ्छचे एभिरादित्वधामेशेरां पर्यपश्यन् अयावायन् देवहेतं सने मामदे एमशतहेमाः सुबेराः य एका इद्वेदयते वसुमर्ता यदाशुषे येषा नो अप्रतिष्कुता इन्द्रो अङ्गा कदा मर्तामराधसं पदाक्षुम्पामिव स्फुरत कदा न शुश्रवद्गिरा इन्द्रो अङ्गा यश्चिद्धित्वा बहुभ्या सुतावान् आविवा आसते उग्रं तत्पत्यते शवा इन्द्रो अङ्गा य इन्द्रसो मापातमो मदस्य विष्ठा चेतते येन हंसेन्या आतृणं तमीमहे येन दशग्वा मध्रेगुं वेपयं तं स्वर्णरं येन समुद्रमावेथा तमीमहे येन सिन्धुं महीरपोरथान् इव प्रचोदयाः पन्था अमृतस्यायात वेतमीमहे येन्द्रानो गधिप्रियः सत्राजिदगो ओह्यः गिरिर्न विश्वतः स्पृतुः पतिर्दिवः अभिः सत्यसोमपा उभे बभूथा रोदसे इन्द्रासे सुन्वातो हृदः पतिर्दिवः त्वं हि शश्वतेनामिन्द्रादर्ता पुरामसे हन्ता दस्योर्मनोर्हृदः पतिर्दिवः ये दोमद्भो मदिन्तरं सिञ्चवाद्भर्यो अन्धसः एवा हि वीरस्तव ते सदा वृदः इन्द्रास्थातर्हरेणान्नकिष्टे पूर्व्यस्तोतिम् उदानं शाशवासा न बन्धना तं वो वाजानां पते महो महिश्रवस्य वाः अप्रायुभिर्यज्ञेभिर्वावृधेन्यम् एतोन्मिन्द्रं स्तवा आमासखा आयास्तोम्यन्नरं कृष्टेर्यो विश्वा अभ्यस्त्वेका इत अगो रुधाय गविषेद्युक्षाय दस्न्यं वचाः घृतात् स्वादे यो मधुनश्च वोचत यस्यामीतानि वीर्यानराधः पर्ये एतवे ज्योतिर्न विश्वमभ्यस्ते दक्षिणा स्तुहीन्द्रं यश्वावदनो ऊर्मिं वाजिनं यमम् अर्योगयं मंहमानं विदाशुषे एवा नूनमुपस्तु हे वै यश्वदशमन्नवम्
सुविद्वांसञ्चर्कृत्यं चरणेनां वेत्था हि निर्ऋतेनां वज्राहस्तपरिव्रजम् अहरहस्यन्द्युः परे पदामिव। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।